कुछ लोग जीवन में बहुत मेहनत करते हैं, फिर भी सफलता उनके दरवाजे तक आते आते मुड़ जाती है। कभी व्यापार रुकता है, कभी परिवार टूटता है और कभी अनजानी अशांति जीवन को जकड़ लेती है। तब समझिए कि वहाँ सिर्फ कर्म की नहीं, कुल और पितृ की कृपा की भी आवश्यकता है। आज का स्तोत्र कुल पितृ कृपा सिद्धि स्तोत्रम उन्हीं शक्ति स्रोतों से जुड़ने का एक माध्यम है जो चुपचाप आपके साथ खड़े हैं और सही क्षण की प्रतीक्षा कर रहे हैं। श्रद्धा से पढ़ें, सुने और जुड़ें अपनी जड़ों से। श्री कुल पितृ कृपा सिद्धि स्तोत्रम। ओम नमः कुलनाथाय पितृदेवान् नमो नमः। सर्वविघ्न विनाशाय नमः श्रेयः प्रदाय च। ये पूज्याः कुलसंस्थाश्च पितरश्च सहायिनः गृहस्थस्य गतिर्धेषु नित्यं सिद्धिप्रदायकाः कुलदेव्याः प्रसादेन पितॄणां च अनुग्रहात् लभ्यते हि महाशक्तिः कार्ये सकले सफलताः। नवग्रह प्रसन्नः स्युः वास्तुदोषविनाशनं कुलपितृप्रणामेन सर्वमङ्गलमस्तु मे। अन्नधनं सुखं सौख्यं यशः कीर्तिः सदा स्थिरं ददति कुलपितृभ्यश्च नित्यं भक्त्या जपेत्तु यः। यत्र पूज्यं पितॄणां च कुलदैवतसमन्वितं तत्रैव भवनं दिव्यं सदा लक्ष्मीनिवासिनी। राजद्वारे च वणिजां कर्मभूमिषु सर्वदा अन्यर्न बाध्यते तत्र कुलपितृप्रसादतः। शिवस्य सन्निधौ नित्यं यत्र पितृगणाः स्थिता तेषां कृपादृशा भक्तः भवसागरतारकः। एतत्सिद्धिप्रदं स्तोत्रं कुलपितृहितं परं श्रद्धया पठति नित्यं स याति परमां गतिम्। ॐ नमः कुलनाथाय पितृदेवान् नमो नमः। सर्वविघ्नविनाशाय नमः श्रेयः प्रदाय च। ये पूज्याः कुलसंस्थाश्च पितरश्च सहायिनः गृहस्थस्य गतिर्धेषु नित्यं सिद्धिप्रदायकाः कुलदेव्याः प्रसादेन पितॄणां च अनुग्रहात् लभ्यते हि महाशक्तिः कार्ये सकले सफलताः। नवग्रह प्रसन्नः स्युः वास्तुदोषविनाशनं कुलपितृप्रणामेन सर्वमङ्गलमस्तु मे। अन्नधनं सुखं सौख्यं यशः कीर्तिः सदा स्थिरं ददति कुलपितृभ्यश्च नित्यं भक्त्या जपेत्तु यः। यत्र पूज्यं पितॄणां च कुलदैवतसमन्वितं तत्रैव भवनं दिव्यं सदा लक्ष्मीनिवासिनी। राजद्वारे च वणिजां कर्मभूमिषु सर्वदा अन्यर्न बाध्यते तत्र कुलपितृप्रसादतः। शिवस्य सन्निधौ नित्यं यत्र पितृगणाः स्थिता तेषां कृपादृशा भक्तः भवसागरतारकः। एतत्सिद्धिप्रदं स्तोत्रं कुलपितृहितं परं श्रद्धया पठति नित्यं स याति परमां गतिम्। ॐ नमः कुलनाथाय पितृदेवान् नमो नमः। सर्वविघ्नविनाशाय नमः श्रेयः प्रदाय च।
ये पूज्याः कुलसंस्थाश्च पितरश्च सहायिनः गृहस्थस्य गतिर्धेषु नित्यं सिद्धिप्रदायकाः कुलदेव्याः प्रसादेन पितॄणां च अनुग्रहात् लभ्यते हि महाशक्तिः कार्ये सकले सफलताः नवग्रह प्रसन्नः स्युः वास्तुदोषविनाशनं कुलपितृप्रणामेन सर्वमङ्गलमस्तु मे अन्नधनं सुखं सौख्यं यशः कीर्तिः सदा स्थिरं ददति कुलपितृभ्यश्च नित्यं भक्त्या जपेत्तु यः यत्र पूज्यं पितॄणां च कुलदैवतसमन्वितं तत्रैव भवनं दिव्यं सदा लक्ष्मीनिवासिनी राजद्वारे च वणिजां कर्मभूमिषु सर्वदा अन्यर्न बाध्यते तत्र कुलपितृप्रसादतः शिवस्य सन्निधौ नित्यं यत्र पितृगणाः स्थिताः तेषां कृपादृशा भक्तः भवसागरतारकः एतत्सिद्धिप्रदं स्तोत्रं कुलपितृहितं परं श्रद्धया पठते नित्यं स याति परमां गतिम् ॐ नमः कुलनाथाय पितृदेवान्नमो नमः सर्वविघ्नविनाशाय नमः श्रेयः प्रदाय च ये पूज्याः कुलसंस्थाश्च पितरश्च सहायिनः गृहस्थस्य गतिर्धेषु नित्यं सिद्धिप्रदायकाः कुलदेव्याः प्रसादेन पितॄणां च अनुग्रहात् लभ्यते हि महाशक्तिः कार्ये सकले सफलताः नवग्रह प्रसन्नः स्युः वास्तुदोषविनाशनं कुलपितृप्रणामेन सर्वमङ्गलमस्तु मे अन्नधनं सुखं सौख्यं यशः कीर्तिः सदा स्थिरं ददति कुलपितृभ्यश्च नित्यं भक्त्या जपेत्तु यः यत्र पूज्यं पितॄणां च कुलदैवतसमन्वितं तत्रैव भवनं दिव्यं सदा लक्ष्मीनिवासिनी राजद्वारे च वणिजां कर्मभूमिषु सर्वदा अन्यर्न बाध्यते तत्र कुलपितृप्रसादतः शिवस्य सन्निधौ नित्यं यत्र पितृगणाः स्थिताः तेषां कृपादृशा भक्तः भवसागरतारकः एतत्सिद्धिप्रदं स्तोत्रं कुलपितृहितं परं श्रद्धया पठते नित्यं स याति परमां गतिम् ॐ नमः कुलनाथाय पितृदेवान्नमो नमः सर्वविघ्नविनाशाय नमः श्रेयः प्रदाय च ये पूज्याः कुलसंस्थाश्च पितरश्च सहायिनः गृहस्थस्य गतिर्धेषु नित्यं सिद्धिप्रदायकाः कुलदेव्याः प्रसादेन पितॄणां च अनुग्रहात् लभ्यते हि महाशक्तिः कार्ये सकले सफलताः नवग्रह प्रसन्नः स्युः वास्तुदोषविनाशनं कुलपितृप्रणामेन सर्वमङ्गलमस्तु मे अन्नधनं सुखं सौख्यं यशः कीर्तिः सदा स्थिरं ददति कुलपितृभ्यश्च नित्यं भक्त्या जपेत्तु यः यत्र पूज्यं पितॄणां च कुलदैवतसमन्वितं तत्रैव भवनं दिव्यं सदा लक्ष्मीनिवासिनी
राजद्वारे च वणिजां कर्मभूमिषु सर्वदा अन्यर्न बाध्यते तत्र कुलपितृप्रसादतः शिवस्य सन्निधौ नित्यं यत्र पितृगणाः स्थिता तेषां कृपादृशा भक्तः भवसागरतारकः एतत्सिद्धिप्रदं स्तोत्रं कुलपितृहितं परं श्रद्धया पठति नित्यं स याति परमां गतिम्। ॐ नमः कुलनाथाय पितृदेवान्नमो नमः सर्वविघ्नविनाशाय नमः श्रेयः प्रदाय च ये पूज्याः कुलसंस्थाश्च पितरश्च सहायिनः गृहस्थस्य गतिर्धेषु नित्यं सिद्धिप्रदायकाः कुलदेव्याः प्रसादेन पितॄणां च अनुग्रहात् लभ्यते हि महाशक्तिः कार्ये सकले सफलताः नवग्रहाः प्रसन्नाः स्युः वास्तुदोषविनाशनं कुलपितृप्रणामेन सर्वमङ्गलमस्तु मे। अन्नधनं सुखं सौख्यं यशः कीर्तिः सदा स्थिरं ददति कुलपितृभ्यश्च नित्यं भक्त्या जपेत्तु यः यत्र पूज्यं पितॄणां च कुलदैवतसमन्वितं तत्रैव भवनं दिव्यं सदा लक्ष्मीनिवासिनी राजद्वारे च वणिजां कर्मभूमिषु सर्वदा अन्यर्न बाध्यते तत्र कुलपितृप्रसादतः शिवस्य सन्निधौ नित्यं यत्र पितृगणाः स्थिता तेषां कृपादृशा भक्तः भवसागरतारकः एतत्सिद्धिप्रदं स्तोत्रं कुलपितृहितं परं श्रद्धया पठति नित्यं स याति परमां गतिम्। ॐ नमः कुलनाथाय पितृदेवान्नमो नमः सर्वविघ्नविनाशाय नमः श्रेयः प्रदाय च ये पूज्याः कुलसंस्थाश्च पितरश्च सहायिनः गृहस्थस्य गतिर्धेषु नित्यं सिद्धिप्रदायकाः कुलदेव्याः प्रसादेन पितॄणां च अनुग्रहात् लभ्यते हि महाशक्तिः कार्ये सकले सफलताः नवग्रहाः प्रसन्नाः स्युः वास्तुदोषविनाशनं कुलपितृप्रणामेन सर्वमङ्गलमस्तु मे। अन्नधनं सुखं सौख्यं यशः कीर्तिः सदा स्थिरं ददति कुलपितृभ्यश्च नित्यं भक्त्या जपेत्तु यः यत्र पूज्यं पितॄणां च कुलदैवतसमन्वितं तत्रैव भवनं दिव्यं सदा लक्ष्मीनिवासिनी राजद्वारे च वणिजां कर्मभूमिषु सर्वदा अन्यर्न बाध्यते तत्र कुलपितृप्रसादतः शिवस्य सन्निधौ नित्यं यत्र पितृगणाः स्थिता तेषां कृपादृशा भक्तः भवसागरतारकः एतत्सिद्धिप्रदं स्तोत्रं कुलपितृहितं परं श्रद्धया पठति नित्यं स याति परमां गतिम्। ॐ नमः कुलनाथाय पितृदेवान्नमो नमः सर्वविघ्नविनाशाय नमः श्रेयः प्रदाय च ये पूज्याः कुलसंस्थाश्च पितरश्च सहायिनः गृहस्थस्य गतिर्धेषु नित्यं सिद्धिप्रदायकाः
कुलदेव्याः प्रसादेन पितॄणां च अनुग्रहात् लभ्यते हि महाशक्तिः कार्ये सकले सफलताः। नवग्रह प्रसन्नः स्यो वास्तुदोषविनाशनं कुलपितृप्रणामेन सर्वमङ्गलमस्तु मे। अन्नधनं सुखं सौख्यं यशः कीर्तिः सदा स्थिरं ददति कुलपितृभ्यश्च नित्यं भक्त्या जपेत्तु यः। यत्र पूज्यं पितॄणां च कुलदैवतसमन्वितं तत्रैव भवनं दिव्यं सदा लक्ष्मीनिवासिनी। राजद्वारे च वणिजां कर्मभूमिषु सर्वदा अन्यर्न बाध्यते तत्र कुलपितृप्रसादतः। शिवस्य सन्निधौ नित्यं यत्र पितृगणाः स्थिता तेषां कृपादृशा भक्तः भवसागरतारकः। एतत्सिद्धिप्रदं स्तोत्रं कुलपितृहितं परं श्रद्धया पठते नित्यं स याति परमां गतिम्। ॐ नमः कुलनाथाय पितृदेवान्नमो नमः। सर्वविघ्नविनाशाय नमः श्रेयः प्रदाय च। ये पूज्याः कुलसंस्थाश्च पितरश्च सहायिनः गृहस्थस्य गतिर्धेषु नित्यं सिद्धिप्रदायकाः। कुलदेव्याः प्रसादेन पितॄणां च अनुग्रहात् लभ्यते हि महाशक्तिः कार्ये सकले सफलताः। नवग्रह प्रसन्नः स्यो वास्तुदोषविनाशनं कुलपितृप्रणामेन सर्वमङ्गलमस्तु मे। अन्नधनं सुखं सौख्यं यशः कीर्तिः सदा स्थिरं ददति कुलपितृभ्यश्च नित्यं भक्त्या जपेत्तु यः। यत्र पूज्यं पितॄणां च कुलदैवतसमन्वितं तत्रैव भवनं दिव्यं सदा लक्ष्मीनिवासिनी। राजद्वारे च वणिजां कर्मभूमिषु सर्वदा अन्यर्न बाध्यते तत्र कुलपितृप्रसादतः। शिवस्य सन्निधौ नित्यं यत्र पितृगणाः स्थिता तेषां कृपादृशा भक्तः भवसागरतारकः। एतत्सिद्धिप्रदं स्तोत्रं कुलपितृहितं परं श्रद्धया पठते नित्यं स याति परमां गतिम्। ॐ नमः कुलनाथाय पितृदेवान्नमो नमः। सर्वविघ्नविनाशाय नमः श्रेयः प्रदाय च। ये पूज्याः कुलसंस्थाश्च पितरश्च सहायिनः गृहस्थस्य गतिर्धेषु नित्यं सिद्धिप्रदायकाः। कुलदेव्याः प्रसादेन पितॄणां च अनुग्रहात् लभ्यते हि महाशक्तिः कार्ये सकले सफलताः। नवग्रह प्रसन्नः स्यो वास्तुदोषविनाशनं कुलपितृप्रणामेन सर्वमङ्गलमस्तु मे। अन्नधनं सुखं सौख्यं यशः कीर्तिः सदा स्थिरं ददति कुलपितृभ्यश्च नित्यं भक्त्या जपेत्तु यः। यत्र पूज्यं पितॄणां च कुलदैवतसमन्वितं तत्रैव भवनं दिव्यं सदा लक्ष्मीनिवासिनी। राजद्वारे च वणिजां कर्मभूमिषु सर्वदा अन्यर्न बाध्यते तत्र कुलपितृप्रसादतः। शिवस्य सन्निधौ नित्यं
यत्र पितृगणाः स्थिता तेषां कृपादृशा भक्तः भवसागरतारकः। एतत्सिद्धिप्रदं स्तोत्रं कुलपितृहितं परं श्रद्धया पठति नित्यं स याति परमां गतिम्। ॐ नमः कुलनाथाय पितृदेवान्नमो नमः। सर्वविघ्नविनाशाय नमः श्रेयः प्रदाय च। ये पूज्याः कुलसंस्थाश्च पितरश्च सहायिनः गृहस्थस्य गतिर्धेषु नित्यं सिद्धिप्रदायकाः। कुलदेव्याः प्रसादेन पितॄणां च अनुग्रहात् लभ्यते हि महाशक्तिः कार्ये सकले सफलताः। नवग्रह प्रसन्नः स्युः वास्तुदोषविनाशनं कुलपितृप्रणामेन सर्वमङ्गलमस्तु मे। अन्नधनं सुखं सौख्यं यशः कीर्तिः सदा स्थिरं ददति कुलपितृभ्यश्च नित्यं भक्त्या जपेत्तु यः। यत्र पूज्यं पितॄणां च कुलदैवतसमन्वितं तत्रैव भवनं दिव्यं सदा लक्ष्मीनिवासिनी। राजद्वारे च वणिजां कर्मभूमिषु सर्वदा अन्यर्न बाध्यते तत्र कुलपितृप्रसादतः। शिवस्य सन्निधौ नित्यं यत्र पितृगणाः स्थिता तेषां कृपादृशा भक्तः भवसागरतारकः। एतत्सिद्धिप्रदं स्तोत्रं कुलपितृहितं परं श्रद्धया पठति नित्यं स याति परमां गतिम्। श्रीकुलपितृकृपासिद्धिस्तोत्रं श्रीकुलपितृदेवार्पणमस्तु।